श्रीगुरुभ्यो नमः। श्रीदत्तात्रेयकवचम्। श्रीपादः पातु मे पादौ ऊरू सिद्धासनस्थितः। पायाद्दिगम्बरो गुह्यम् नृहरिः पातु मे कटिम्। नाभिम् पातु जगत्स्रष्टो उदरम् पातु तलोदरः। कृपालुः पातु हृदयम् षड्भुजः पातु मे भुजौ। स्रक्कुण्डीशूलढमरु शङ्खचक्रधरः करान् पातु कण्ठम् कम्बुकण्ठः। सुमुखः पातु मे मुखम्। जिह्वाम् मे वेदवाक् पातु नेत्रम् मे पातु दिव्यदृक्। नासिकाम् पातु गन्धात्मा पातु पुण्यस्रवाश्रुती। ललाटम् पातु हंसात्मा शिरः पातु जटाधरः। कर्मेन्द्रियाणि पात्वीसः पातु ज्ञानेन्द्रियाण्यजः। सर्वान्तरोऽन्तःकरणम् प्राणान् मे पातु योगिराट्। उपरिष्टादधस्ताच्च पृष्ठतः पार्श्वतोऽग्रतः। अन्तर्बहिश्च माम् नित्यम् नानारूपधरोऽवतु। वर्जितम् कवचेनान्यात् स्थानम् मे दिव्यदर्शनः। राजतः शत्रुतो हिंसात् दुष्प्रयोगादितो मतः। आधिव्याधिभयार्तिभ्यो दत्तात्रेयः सदावतु। धनधान्यगृहक्षेत्र स्त्रीपुत्रपशुकिङ्करान् ज्ञातींश्च पातु मे नित्यम् अनसूयानन्दवर्धनः। बालोन्मत्तपिशाचाभो द्युनिट्सन्धिषु पातु माम्। भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः। य एतद्दत्तकवचम् तन्नः ह्यात् भक्तिभावितः। सर्वानर्थविनिर्मुक्तो ग्रहपीडाविवर्जितः। भूतप्रेतपिशाचाद्यैः देवैरप्यपराजितः। भुक्त्वात्र दिव्यान् भोगान् स देहान्ते तत्पदम् व्रजेत्। इति श्रीवासुदेवानन्द सरस्वती विरचितम् श्रीदत्तात्रेयकवचम्।